इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य मध्यप्रदेशस्य खजुराहो स्थले केन बेतवा राष्ट्रिय नदी संयोजन परियोजनायाः शिलान्यासं स्थापितवान्। राष्ट्रमद्य पूर्व प्रधानमन्त्रिणः अटल बिहारी वाजपेयी वर्यस्य शततमीं जयन्तीं सुशासन दिवसत्वेन आमानयति। केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः अद्य नवदिल्ल्यां 10,000,000 नवस्थापिताः बहुद्देशीय प्राथमिक कृषि सहकारी संस्थाः, दुग्धोत्पादक मत्स्यपालन सहकारी संस्थाः च राष्ट्राय समर्पितवान्। अद्य कजाकिस्तानदेशे अक्ताउ विमानस्थानकस्य समीपे यात्रिविमान दुर्घटनायां 50,000 जनाः मृत्युम् उपगताः। अपि च क्रिसमस पर्व अद्य सम्पूर्ण जगति महता उल्लासेन परिपाल्यते। ईसा मसीहस्य जयन्त्यवसरे इदं पर्व आमान्यते। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य पूर्व प्रधानमन्त्रिणः भारतरत्न अटल बिहारी वाजपेयी वर्यस्य शततम्यां जयन्त्यां मध्यप्रदेशस्य खजुराहो स्थले देशस्य प्रथमायाः महत्वाकांक्षिणः बहुद्देशीय केन बेतवा राष्ट्रिय नदी संयोजन परियोजनायाः शिलान्यासं कृतवान्। अत्रावधौ प्रधानमन्त्रिणा देशस्य प्रथमायाः ओंकारेश्वर फ्लोटिंग सोलर इत्येतस्याः परियोजनायाः अपि उद्घाटनं विहितम्। इस एक वर्ष में एमपी में विकास को एक नई गति मिली है। आज भी यहां हजारों करोड़ रुपए की विकास परियोजनाओं की शुरुआत हुई है। आज ऐतिहासिक केन बेतवा लिंक परियोजना का, दौधन बांध का, ओमकारेश्वर फ्लोटिंग सोलर प्लांट उसका भी लोकार्पण हुआ है। अत्रावसरे 53,000,000 संख्यकानाम् अटल ग्राम सुशासन भवनानां भूमिपूजनमपि प्रधानमन्त्री अकरोत्। श्रीमोदी वाजपेयी वर्यस्य स्मृतौ एकां प्रैषचीटिकां मुद्रामपि प्रकाशितवान्। अत्रावसरे प्रधानमन्त्री प्रोक्तवान् यत् भारतीय जनता पार्टीति दलाय सुशासनं केवलम् एकदिवसीय समायोजनं नास्ति, अपितु प्रशासनस्य अभिज्ञानं वर्तते। पूर्व प्रधानमन्त्रिणः अटल बिहारी वाजपेयी वर्यस्य स्मृतयः विनिमयीकृत्य श्रीमोदी न्यगादीत् यत् अटलवर्यः सुशासनस्य उत्तमसेवायाः च प्रेरणास्रोतः अस्तीति। अटल जी की जयंती का ये पर्व सुशासन की, सुसेवा की हमारी प्रेरणा का भी पर्व है। थोड़ी देर पहले जब मैं अटल जी की स्मृति में डाक टिकट और स्मारक सिक्का जारी कर रहा था तो अनेक पुरानी बातें मन में चल रही थी। बरसों तक उन्होंने मुझ जैसे अनेक कार्यकर्ताओं को सिखाया, संस्कारित किया है। देश के विकास में अटल जी का योगदान अमिट रहेगा। प्रधानमन्त्री बाबा साहेब अम्बेडकरस्य भूमिकां प्रशंसयन् अवदत् यत् भारतस्य जलसंसाधनानां सुदृढीकरणाय, जलप्रबन्धनाय, जलबन्ध निर्माणाय च डॉ अम्बेडकरस्य दूरदर्शिता महत्वपूर्णं योगदानं प्रदत्तवती। देशे पर्यटनं प्रवर्धयितुं प्रशासनस्य प्रयत्नान् उल्लेखयन् श्रीमोदी आश्वासितवान् यत् केन्द्रप्रशासनं देशविदेशयोः समेषां पर्यटकानां कृते सौकर्याणि समेधितुं नैरन्तर्येण प्रयत्मानं विद्यते। एतस्मिन् कार्यक्रमे मध्यप्रदेशस्य राज्यपालः मंगूभाई पटेलः, मुख्यमन्त्री डॉ मोहन यादवः, केन्द्रीय जलशक्तिमन्त्री CR पाटिलः च उपस्थिताः आसन्। अवधेयं वर्तते यत् केन बेतवा राष्ट्रिय नदी संयोजन परियोजना 5,644 कोटि रूप्यकाणां व्ययेन स्थापितास्ति। एषा परियोजना मध्यप्रदेशस्य, उत्तरप्रदेशस्य च विभिन्न जनपदेभ्यः सिंचन सौविध्यानि प्रदास्यति, येन लक्षशः कृषकपरिवाराः लाभान्विताः भविष्यन्ति। अस्याः परियोजनायाः कारणात् अस्य क्षेत्रस्य जनानां कृते पेयजलापूर्तिरपि भविष्यति।
राष्ट्रपतिः द्रौपदी मुर्मुः उपराष्ट्रपतिः जगदीप धनखडः प्रधानमन्त्री नरेन्द्रमोदी च पूर्वप्रधानमन्त्रिणः अटलबिहारी वाजपेयिनः 100तम जयन्त्यवसरे राजधान्यां नवदिल्ल्यां सदैव अटल स्मारके पुष्पाञ्जलिम् अर्पितवन्तः। अत्रावसरे पूर्व राष्ट्रपतिः रामनाथ कोविन्दः, रक्षामन्त्री राजनाथ सिंहः, लोकसभाध्यक्षः ओम बिरलाः, भाजपेति दलस्य राष्ट्रियाध्यक्षः जेपी नड्डाः, अन्ये च जनाः पूर्वप्रधानमन्त्रिणे पुष्पाञ्जलिम् अर्पितवन्तः। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः अद्य नवदिल्ल्यां 10,000+ नवस्थापिताः बहुद्देशीय प्राथमिक कृषि सहकारी संस्थाः, दुग्धोत्पादक मत्स्यपालन सहकारी संस्थाः च राष्ट्राय समर्पितवान्। असौ राष्ट्रिय सहकारिता सम्मेलनस्य समये नवसंघटित सहकारिता समितये पञ्जीकरण प्रमाणपत्राणि रूपे किसान क्रेडिट कार्ड, माइक्रो एटीएम इत्येतानि च वितरितवान्। एतैः वित्तीयपत्रैः पञ्चायतेषु ऋणसुविधाः, वित्तीय समावेशं च वर्धिष्यति। अपि च ग्रामीणेभ्यः योजनानां लाभः सरलतया भविष्यति। एताः समितयः ग्रामीणक्षेत्रेषु सहकारी संस्थानानां विकासकार्ये सहायकाः भविष्यन्ति। मन्त्रिणा सबलं प्रकाशितं यत् पूर्वं यदा देशे आधारभूत संरचनाभ्यः प्राथमिकता नैव प्रदत्ता आसीत् तदा पूर्वप्रधानमन्त्रिणा अटलबिहारी वाजपेयी वर्येण स्वर्णिम चतुर्भुज मार्गः शुभारम्भितः। प्रधानमन्त्री नरेन्द्रमोदी आगामे शुक्रवासरे स्वामित्व योजनायाः अन्तर्गतं 50 लक्षाधिक संख्यकानि सम्पत्तिपत्राणि वितरिष्यति। श्रीमोदी योजनायाः लाभार्थिभिः सह संवादमपि समाचरिष्यति। योजनायाः अन्तर्गतं ग्राम्य जनसंख्यासु उत वा निवासक्षेत्रेषु प्रत्येकं निवसते सम्पत्ति स्वामिने अधिकारस्य प्रतिवेदनं प्रदास्यते। पञ्चायती राज मन्त्रालयेन उक्तं यत् स्वामित्व योजना एतेषां भूस्वामिनां स्वसम्पत्त्याः मुद्रीकरणं कृत्वा सक्षमं ऋणप्राप्त्यर्थं साहाय्यं करिष्यति तथा च सम्पत्ति सम्बद्ध विवादान् न्यूनीकरणं करिष्यति। पञ्चायती राज सचिवेन विवेक भारद्वाजेन वार्ताहरैः सह वार्तालापं कुर्वता उक्तं यत् अस्याः योजनायाः अन्तर्गतं ड्रोन इत्येतस्य निरीक्षणेन प्रायशः 17,000,000 यावत् ग्रामाणां निरीक्षणं जातम्। क्रिसमस पर्व अद्य सम्पूर्ण जगति महतोल्लासेन परिपाल्यते। ईसा मसीहस्य जयन्त्यवसरे इदं पर्व आमान्यते। अस्मिन् पर्वणि जनाः परस्परम् उपहारान् वितरन्ति। राष्ट्रपतिः द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखडः, प्रधानमन्त्री नरेन्द्रमोदी च जनेभ्यः क्रिसमस पर्वणः शुभकामनाः अयच्छन्। एकस्मिन् सन्देशे राष्ट्रपतिः द्रौपदी मुर्मुः उक्तवती यत् क्रिसमस पर्व प्रेम्णः सद्भावनायाश्च सन्देशं यच्छति। उपराष्ट्रपतिना उक्तं यत् इदं पर्व सद्भावं, सहानुभूतिं, क्षमां च स्मारयति। अत्रावसरे प्रधानमन्त्री नरेन्द्रमोदी अवोचत् यत् पर्वाणां ऋतुः समेभ्यः प्रसन्नतां, शान्तिं, समृद्धिं च यच्छेत् इति। अद्य कजाकिस्तान देशस्य अक्ताउ विमानस्थानकस्य समीपे यात्रिविमानं दुर्घटितम्। 50 जनाः मृत्युं सम्प्राप्तवन्तः। अजरबैजान विमानसेवायाः विमानम् अजरबैजान देशस्य बाकूतः रूसदेशस्य ग्रोजनीं नगरं प्रति गच्छदासीत्। 67 यात्रिणः, चालकदलस्य च 5 सदस्याः च विमाने आरूढाः आसन्। कुञ्झटिकायाः कारणेन विमानस्य मार्गः परिवर्तितः। कजाकिस्तान देशस्य स्वास्थ्यमन्त्रिणा अकमारल अल्नाजारोवा इत्यनेन उक्तं यत् प्रारम्भिक प्राप्त प्रतिवेदनेषु दुर्घटनायां 6 जनाः जीविताः आसन्, येषां स्थितिः गभीरा वर्तते। अन्ते च मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्रमोदी अद्य मध्यप्रदेशस्य खजुराहोस्थले केन बेतवा राष्ट्रिय नदी संयोजन परियोजनायाः शिलान्यासं स्थापितवान्। अद्य सम्पूर्ण देशे क्रिसमस पर्व इति उल्लासेन परिपाल्यते इति वार्ताः।